ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनम्। ॐ श्रीमहागणपतये नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः। गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गजाननं भूतगणातिसेवितं कपित्थजम्बोफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजम्। ॐ श्रीमहागणपतये नमो नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती दीनामवित्र्यवतो आनो दिवो बृहतः पर्वतादा सरस्वती यजता गन्तु यज्ञम्। अवन् देवी जुजुषाणा घृदाची शग्मान्नो वाचमुषती शृणोतु। ॐ श्रीवाग्देव्यै नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ श्रीविघ्नेश्वरायै नमः। ध्यायामि, ध्यानं समर्पयामि। ॐ श्रीविघ्नेश्वरायै नमः। आवाहयामि, स्थापयामि, पूजयामि। ॐ श्रीविघ्नेश्वरायै नमः। ध्यानं समर्पयामि, आवाहयामि, स्थापयामि, पूजयामि। ॐ श्रीविघ्नेश्वरायै नमः। रत्नसिंहासनं समर्पयामि। ॐ श्रीविघ्नेश्वरायै नमः। पादयोः पाद्यं पाद्यं समर्पयामि। हस्तयोः अर्घ्यं अर्घ्यं समर्पयामि। मुखे आचमनं समर्पयामि। स्नानं समर्पयामि। स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि। ॐ श्रीविघ्नेश्वरायै नमः। वस्त्रोत्तरीयं समर्पयामि। उपवीतार्थं च आभरणानि समर्पयामि। ॐ श्रीविघ्नेश्वरायै नमः। दिव्यः परिमलहरिद्रा कुङ्कुमं समर्पयामि। दिव्यगन्धान् धारयामि। गन्धं समर्पयामि। ॐ श्रीविघ्नेश्वरायै नमः। पुष्पमालिकां समर्पयामि। पुष्पैः पूजयामि। ॐ श्री विनायकाय नमः। ॐ सुमुखाय नमः। ॐ एकदन्ताय नमः। ॐ कपिलाय नमः। ॐ गजकर्णकाय नमः। ॐ लम्बोदराय नमः। ॐ विकटाय नमः। ॐ विघ्नराजाय नमः। ॐ विनायकाय नमः। ॐ धूमकेतवे नमः। ॐ गणाध्यक्षाय नमः। ॐ बालचन्द्राय नमः। ॐ गजाननाय नमः। ॐ वक्रतुण्डाय नमः। ॐ शूर्पकर्णाय नमः। ॐ हेरम्बाय नमः। ॐ स्कन्दपूर्वजाय नमः। ॐ श्रीमहागणपतये नमः। ॐ श्रीसिद्धिविनायकस्वामिने नमो नमः। ॐ श्री महागणपतये नमो नमः। सकलाराधनैः स्वर्चितम्। ॐ श्री महागणपतये नमः। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्नि कालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ श्री नटराजपरमात्मने नमो नमः। ॐ निधनपदये नमः। निधनपदान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। स्वर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। शर्वाय नमः। शर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत् सोमस्य सूर्यस्य सर्वलिङ्गः स्थापयति पाणिमन्त्रं पवित्रम्। सत्यो जातं प्रपद्यामि सत्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां। भवोद्भवाय नमः। वामदेवाय नमो। ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे हस्तु सदा शिवो। नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अंबिकापदये उमापदये पशुपदये नमो नमः। हृदगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु। पुरुषो वै रुद्रः सन्महो नमो नमः। विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं जयत्। सर्वो एष रुद्रस्तस्मै रुद्राय नमो अस्तु। कद्रुद्राय प्रचेदसे मीडुष्टमाय दव्यसे वोचेमशन्तमहं हृते। सर्वो एष रुद्रस्तस्मै रुद्राय नमो अस्तु। ॐ श्री रुद्राय पशुपतये नमो नमः। ॐ श्री नटराज परमात्मने नमो नमः। ॐ श्री नटराज परमात्मने नमो नमः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ श्री रुद्राय पशुपतये नमः। ॐ श्री नटराज परमात्मने नमो नमः। सकलाराधनैः स्वर्चितम्। ॐ श्री नटराज परमात्मने नमः। पादुका आभरणानि सर्वराजोपचारान् समर्पयामि। सकलाराधनैः स्वर्चितम्। ॐ श्री पार्वती समेत श्री परमेश्वराय नमः। सर्वराज श्री पार्वती समेत श्री परमेश्वराधीन सर्वश्रेयो अभिवृद्धिरस्तु। पुष्पवान् प्रजावान् पशुमान् भवति। चन्द्रमः वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि। परमेश्वरार्पणमस्तु। ॐ शान्ति शान्ति शान्तिः। அம்மா, யாராவது ஒருத்தவங்க வாலண்டியர். இந்து, இந்து. Sunita. Yours. Sunita எங்க? லக்ஷ்மண். லக்ஷ்மண் தானே? தானே? ஃபஸ்ட்டு சாமி. Girls come first, they will go, then let us take. Amrita, Amrita. Nandini. Nandini. Kaveri. இருடா, பேர் வர வர கூப்பிடுறோம். Wait, wait. Kaveri, வர வர கூப்பிடுறோம். வணக்கம். Advika. Always two hands, okay? Same thing. இங்கே இப்படி நேரம் விடக்கூடாது, கிராஸ். ரமீனா. தூங்கிட்டாரு.